हरिचन्दपुत्रका उदवरण्यवृष्पर्धदा ॐ अयं मुहूर्त शुभमुहूर्त अस्तु। देवदेवोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य देवदेवस्य जगत्कुटुम्बिनः अत्र पृथिव्यां जम्बूद्वीपे भरतवर्षे भरतखण्डे शकाब्दे मेरोर्दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरदिक्प्रदेशे कृष्णागोदावर्योर्मध्यदेशे भाग्यनगरे सचिवालयस्थले भगवद्भागवताचार्य सन्निधो अस्मिन् वर्तमानं व्यावहारिकदान्द्रमानेन श्री स्वस्ति श्री क्रोधिनाम संवत्सरे दक्षिण अस्मिन् वर्तमान व्यावहारिकदान्द्रमानेन सौभाग्यदां भाग्यदां हस्ताभ्याम भयप्रदां मणिगणैर्नानाविधैर्भूषितां ताभीष्टबलप्रदां हरिहर ब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधभिर्युक्तां सदा शक्तिभिः सरोजहस्ते धवलधरां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवन भोजगरे प्रसीदमज्ञो ओम श्री राज्यलक्ष्मी स्वरूपिण्यै नमः। ध्यायामि आवाहयामि आसनं समर्पयामि ओम अर्घ्यं समर्पयामि हृदाश्च पुण्डरीकानि समुद्रस्य गृहायिमे गन्धद्वारान्दुरादरिशां नित्यवष्टाङ्गरीशिनीं ईश्वरीं सर्वभूतानां तामिहो भक्वये श्रियो ओम सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां लयां पद्मां तुजिं स्वाहां स्वदां सुतां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीं वसुदां वसुधारिणीं नमामि कमलां कान्तां क्षिपां क्षीरोदसम्भवां पदां बुद्धिं वरगां हरिवल्लभामशोकाममृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरौ पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रदहोदरीं चतुर्भुजां चन्द्ररूपाम् इन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं दुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमालयाम्बरां श्रियो भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रीणसौम्यां शुभप्रदां नृपवेश्मगतानन्दां वरलक्ष्मीं वधुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गा महाकाले ब्रह्मविष्णुदिवात्मिकां मामि भुवनेश्वरीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूततमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां लोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। शुद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना वरदा भवा। ओम मानोहिकंसेर्जातवेदो कामश्वं वरुषं जगते अविप्रदग्नागः श्रियामा परिपादय तं राजं च विराजं च भेत्रेर्याजनो गृहे लक्ष्मीराष्ट्रस्तयामुखे तयामास गोसृजामसि उल्लासपल्लविदपालित सप्तलोके निर्वाहकोरगितनेमि कटाक्षलीला श्रीरङ्गहर्म्यदलमङ्गलदीपरेखां श्रीरङ्गराजमहिषीं श्रियमाश्रयामः। श्रीराज्यलक्ष्मी स्वरूपिणी महालक्ष्मी देवताभ्यो नमः। इमो कूष्माण्डबलिहो
गृहाणा ओम फलिनेरया अबला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रदोतास्तानमञ्जन्वगोहसः फलं मनोरथं पुत्रपौत्र प्रवर्धनम् यस्मात् तस्मात् प्रजानेन अदस्यान्तिं प्रयच्छ मे ॐ ममाग्ने परचो विहवेश्वस्तु वयन्त्वेन्धनस्तर्वभुषेम मह्यन्नमन्तां प्रदिशश्च दस्र द्रवन्देवो बृहस्पतिः ద్వంద ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రో ధారయదాం. అద్భుతమైన దృశ్యం ఆవిష్కరించబడుతోంది. తెలంగాణ తల్లి మనందరికీ చల్లని ఆశీస్సులు అందిస్తున్న వేళ ఇది. జాతి ఆత్మగౌరవ ప్రతీకగా, అస్తిత్వ పతాకగా, జీవన గమ్యాన్ని నిర్దేశించే దీపికగా ఆవిష్కరించిన గౌరవనీయులైన ముఖ్యమంత్రి వర్యులకు, పాల్గొన్న డిప్యూటీ సీఎం గారికి, మంత్రులకు, పెద్దలకు అందరికీ హృదయపూర్వక శుభాకాంక్షలు. ధ్రువేణ హవిషా కస్మయ దేవాదే పురవన్న అయం బ్రహ్మణస్పదే. రాష్ట్రం ధారయదాం ధ్రువం